श्री आदिनाथाय नमोऽस्तु तस्मै येनोपदिष्टा हठयोगविद्या विभ्राजते प्रोन्नतराजयोगम् आरोढुमिच्छोरधिरोहिणीव प्रणम्य श्रीगुरुं नाथम् स्वात्मा रामेण योगिना केवलं राजयोगाय हठविद्योपदिश्यते अत्याहारः प्रयासश्च प्रजल्पो नियमाग्रहः जनसङ्गश्च लौल्यञ्च षड्भिर्योगो विनश्यति उत्साहात् साहसात् धैर्यात् तत्त्वज्ञानाच्च निश्चयात् जनसङ्गपरित्यागात् षड्भिर्योगः प्रसिद्ध्यति अथ यमनियमाः अहिंसा सत्यमस्तेयम् ब्रह्मचर्यं क्षमा धृतिः दयार्जवं मिताहारः शौचं चैव यमादश तपः सन्तोष आस्तिक्यं दानमीश्वरपूजनं सिद्धान्तवाक्यश्रवणं ह्रीमती च तपोहुतम् नियमादश सम्प्रोक्ताः योगशास्त्रविशारदैः अथ आसनम् हठस्य प्रथमाङ्गत्वात् आसनं पूर्वमुच्यते कुर्यात्तदासनं स्थैर्यम् आरोग्यं चाङ्गलाघवम् सिद्धं पद्मं तथा सिंहं भद्रं वेति चतुष्टयम् श्रेष्ठं तत्रापि च सुखे तिष्ठेत् सिद्धासने सदा आसनं कुम्भकं चित्रं मुद्राख्यं करणं तथा अथ नादानुसन्धानम् अभ्यासानुक्रमो हठे ब्रह्मचारी मिताहारी त्यागी योगपरायणः अब्दादूर्ध्वं भवेत् सिद्धः नात्र कार्या विचारणा सुस्निग्धमधुराहारः चतुर्थांशविवर्जितः भुज्यते शिवसम्प्रीत्यै मिताहारः स उच्यते पुष्टं सुमधुरं स्निग्धं गव्यं धातुप्रपोषणं मनोभिलषितं योग्यं योगी भोजनमाचरेत् चले वाते चलं चित्तं निश्चले निश्चलं भवेत् योगी स्थाणुत्वमाप्नोति ततो वायुं निरोधयेत् प्रातर्मध्यं दिने सायम् अर्धरात्रे च कुम्भकान् शनैरशीतिपर्यन्तं चतुर्वारं समभ्यसेत् प्राणायामेन युक्तेन सर्वरोगक्षयो भवेत् अयुक्ताभ्यासयोगेन सर्वरोगसमुद्गमः धौतिर्बस्तिस्तथा नेतिः त्राटकं नौलिकं तथा कपालभातिश्चैतानि षट्कर्माणि प्रचक्षते तत्र धौतिः चतुरङ्गुलविस्तारं हस्तपञ्चदशायतं
गुरूपदिष्टमार्गेण सिक्तं वस्त्रं शनैर्ग्रसेत् पुनः प्रत्याहरेच्चैतत् उदितं धौति कर्म तत्। अथ मनोन्मनी मारुते मध्यसञ्चारे मनस्थैर्यं प्रजायते यो मनः सुस्थिरीभावः सैवावस्था मनोन्मनी। अथ कुम्भकभेदाः सूर्यभेदनमुज्जायी शीत्कारी शीतली तथा भस्त्रिका भ्रामरी मूर्च्छा प्लाविनीत्यष्टकुम्भकाः। वपुः कृशत्वं वदने प्रसन्नता नादस्फुटत्वं नयने सुनिर्मले अरोगता बिन्दुजयोऽग्निदीपनम् नाडीविशुद्धिर्हठसिद्धिलक्षणम्। महामुद्रा महाबन्धः महावेधश्च खेचरी उड्डीयानं मूलबन्धश्च बन्धो जालन्धराभिधः करणी विपरीताख्या वज्रोलीशक्तिचालनम् इदं हि मुद्रादशकम् जरामरणनाशनम्।